तस्य कोऽपि सन्देहः अस्ति चेत् तस्मिन् श्लोके कोऽपि सन्देहः अस्ति चेत् कृपया प्रश्नमर्हन्ति। उक्तविषये वा सन्देहः अस्ति चेदपि प्रष्टुं शक्नुवन्ति। यदि नास्ति चेत् कोऽपि तर्हि साक्षात् गच्छामः कक्षाम्, इत्युक्ते साक्षात् गच्छामः पाठं। महोदय, एकं प्रष्टुम् इच्छामि। गतकक्षां भवता एकं पदम् उपयुक्तं, तत्र चिन्त्यमानम् इति। तर्हि कर्मणि प्रयोगस्यापि एषः प्रत्ययः भवति वा इति, वर्तमानः इति शत्रुप्रत्ययः अस्ति। तर्हि सत्यं तत्र क्तप्रत्ययः क्तवतु प्रत्ययः इति भूतकृदन्तौ द्वौ स्तः, तथैव शत्रुप्रत्ययः शानच् प्रत्ययः इति वर्तमानकृदन्ते प्रत्ययौ स्तः। विद्यर्थककृदन्ते प्रत्ययत्रयं सन्ति, प्रत्ययत्रयमस्ति, त्रयः प्रत्ययाः सन्ति, ये तु यत् प्रत्ययः, तव्यत् प्रत्ययः, तथैव अनीयर् प्रत्ययः इति। अस्माभिः ज्ञातव्यः यत् विद्यर्थककृदन्तानाम् अन्यविकल्पः नास्ति, तेषां सर्वेषामपि सर्वदा उपयोगः कर्मणीरूपेणैव भवति। मया ज्ञातव्यः, मया द्रष्टव्यः, मया श्रोतव्यः, मया पठनीयः, मया लेखनीयः इति सर्वेपि शब्दाः, सर्वेपि विद्यर्थककृदन्ताः सदा सर्वदा एतस्मिन्नेव कर्मणि प्रयोगे एव उपयोक्तव्याः, तत्र सन्देहः नास्ति। सर्वदा तस्य शब्दस्य प्रयोगः अस्ति चेत् तस्य तृतीयाविभक्तिशब्दः स्यादेव, स एव कर्ता, तृतीयाविभक्तौ यः भवति स एव कर्ता। मया द्रष्टव्यः, कः द्रष्टव्यः? बालः द्रष्टव्यः, इत्युक्ते बालः मां पश्यति इति न, अहं बालकं पश्यामि इत्यस्य अर्थः मया बालकः द्रष्टव्यः इति। तत् कदाचित् लिङ्गानुसारमपि, कदाचित् न, सर्वदा लिङ्गानुसारमपि भवति। अतः केषाञ्चन जनेभ्यः, जनानां तत्र महान् क्लेशः, मया बालिका द्रष्टव्या इति भवति चेत् नन्निन्द हुडुगियु नोडल् पडबेकु इति, कन्नडभाषायां पडबेकु इति क्वचित् अव्ययार्थे भविष्यति। परन्तु अत्र किं भवति, मया बालिका द्रष्टव्या, मया पुस्तकं पठनीयम्, मया ग्रन्थः अवलोकितव्यः इति तत्र लिङ्गनिर्देशः अपि अस्ति इत्यस्य। तत्र प्रत्ययत्रयमस्ति, तस्य लिङ्गत्रयमस्ति, तस्य प्रत्येकस्यापि चतुर्विंशतिरूपाणि सन्ति। कथं काम्प्लेक्स् अस्ति पश्यतु। काम्प्लेक्स् इत्युक्ते अर्थः कः अत्र इत्युक्ते नव लिङ्गत्रयं, तथैव किमिति तस्य प्रत्ययत्रयं, नव गुणितं 24 किमर्थं? गम्यः, गम्या, गम्यम्, तद्वर्तते एव। तथैव गम्यः, गम्यो, गम्याः, गम्यं, गम्यो, गम्यान्, गम्येन, गम्याभ्यां, गम्यैः, तद् 24 भविष्यत्येव। अतः 24 × 3 × 3 इत्युक्ते तदेव आगतं किल। इत्युक्ते हत्रत्र 800 शब्दगळु बरी विद्यर्थकगळु प्रति धातुविगे तद् भविष्यति। तत्र सन्देहः नास्ति, तत्र अन्यमार्गः अपि नास्ति। तत् त्यजामः, ज्ञातवन्तः वयम् इति त्यजामः। अत्र क्तप्रत्ययं प्रति आगच्छामश्चेत्, क्तप्रत्ययं प्रत्ययः नाम भूतकृदन्तः, भूतकालात् सूचकः कृदन्तः। तत्र किं भवति,
प्रथमः प्रत्ययः तस्य विषये तस्य पुनः रूपद्वय तस्य अर्थः तत् अहं गृहकर्म भवति अहं ग्रामः गतः नाम भवान् ग्रामः वा न अहं समीचीनं नास्ति देवालयः गतः परन्तु वाक्ये तस्य प्रयोगश्चेत् अहं देवालयं गतवान् इति तत्र शब्दः इति तत्र भावः भवति तत्र विशेषः न उभयोरपि तस्य भवितुम् अर्हति नागराज महोदयस्य इंटरनेट समस्या अस्ति इति मन्ये अतः सः प्रायशः महोदयः पुनः आगमिष्यति निरीक्षणं कुर्मः किञ्चित् निरीक्षणं कुर्मः महोदय आगमिष्यति इति पश्यामः तावता कर्मणि प्रयोगे प्रायशः बहवः सन्देहाः सन्ति यतोहि अत्र बहवः प्रवेशाः एकमेव प्रविष्टवन्तः इति कारणेन प्रायशः ते अधिकं न जानन्ति चिन्ता मास्तु मन्दं मन्दं वयम् अवगन्तुं शक्नुमः इति नागराज महोदय आगतवान् इति मन्ये हरि ओम् आगतवान् परन्तु कुत्र कदा तत्र अपगतम् इति न जाने अहं किं वदन् आसम् भूतकृदन्तः अभूत्वा भूतस्य भूतम् अभूत्वा आरम्भम् एव आरम्भः केवलम् अस्तु भूतकृदन्तस्य प्रत्ययद्वयम् एकं तु एकस्तु क्त प्रत्ययः अपरस्तु क्त
क्तवतु प्रत्ययः क्त प्रत्ययस्य पुनः रूपद्वयम् रूपद्वयम् नाम तत्र क्त प्रत्ययः यदि केवलं कर्तृत्वेन तस्य प्रयोगः चेत् तद् सुकराय भवति तत् तस्य सामान्यार्थः भवति उदाहरणार्थं ह्यः अहं मैसूर गतवान् किल अस्तु तत् वदामि किम् अभवत् इति अहं तु गतः तत्र किम् अभूत् इति यदि वदामि चेत् अहं तत्र गतः इति यदा वदामि तत्र दोषः नास्ति परन्तु अहं मैसूरुनगरं गतः इति वदामि चेत् तद्दोषः अहं विद्यालयं गतः नास्ति तत्र प्रयोगः तथा न करणीयः तर्हि किं करणीयम् इत्युक्ते मया विद्यालयः गतः तत्र कर्मणि प्रयोगः एव करणीयः कुतः विद्यालयः इति कश्चन कर्मपदमस्ति इति कारणेन पुनः चिन्तनीयश्चेत् तत्रैव पुनः अस्य कस्य क्तवत् प्रत्ययस्य तादृशः नियमः नास्ति सः सर्वदा कर्तरि प्रयोगे एव तस्य प्रयोगः सः एकः भागः वर्तमानकृदन्ते किं भवति तस्य पुनः रूपद्वयं तत् शत्रुप्रत्ययः शानच् प्रत्ययः इति तत्र शत्रुशब्दस्य तकारस्य ऋकारः रकारः उकारश्च न शत्रुप्रत्ययः तस्य शत्रुप्रत्ययस्य सामान्यतः कर्तरि प्रयोगे एव विहितं विहितः सः प्रत्ययः द्वितीयः विचारः नाम पुनः सः केवलं परस्मैपदिधातूनां रूपं प्राप्नोति आत्मनेपदिधातूनां शत्रुप्रत्ययः सामान्यतः न भवति विद्यन् इति न भवति वर्धन् इति न भवति तर्हि किं करणीयं नाम आत्मनेपदिधातूनां किं भवति एतत् शानच् प्रत्ययः भवति इत्युक्ते वर्धमानः विद्यमानः लभमानः एवं तत्रापि पुनः यदि कर्मणि प्रयोगे अस्य वर्तमानकृदन्ते शब्दानां प्रयोगः भवितुमर्हति वा इति प्रश्ने सति धातुः पुनः यकारः पुनः शानच् प्रत्ययस्य रूपाणि स्थापयामश्चेत् तत् कर्मणि शानच् प्रत्ययः इति कथ्यते हस्यमानः हस् इति धातुः अस्ति हसन् इति शब्दः समीचीनम् अस्ति तत्र दोषः नास्ति परन्तु सः हस्यमानः अस्ति इत्युक्ते अवनु नोडि नगल्पडुत्तिद्दाने इत्यस्मिन् अर्थे नगल्पडुत्तिद्दाने नगु अल्पडुत्तिद्दाने इत्यस्मिन् अर्थे सः हस्यमानः अस्ति सः वर्धमानः अस्ति मात्रा पुत्रः वर्ध्यमानः भवति बेळसल्पडुत्ताने इति तत्र अर्थः अतः तत्र कर्मणि शानच् इत्यपि विशिष्टः रूपः अस्ति कालक्रमेण प्रायः वयं तस्यापि ज्ञानं प्राप्तुं शक्नुमः इदानीं सुलभतया एवं ज्ञातुं प्रयत्नं कृतवन्तः वयं जानीमः वयं ज्ञातवन्तः वा इति विचिन्त्य अग्रे गन्तुं शक्नुमः अन्यः कोऽपि किं प्रथमम् अवगतं वा किमपि वक्तव्यं ये ये इदानीं प्रायशः परिचयकक्षायां सन्ति ते प्रायशः तद् कर्मणि विषये एव न जानन्ति तथा अस्ति चेत् कृपया सूचयन्तु यावत् शक्यं महोदयः वदति पश्यतु यस्य कस्यापि वा एतद् वाक्यं युक्तमेव किल यावत् शक्नोति सः तावत् जानाति आम् महोदय तत्र भवता उक्तं सामान्यतया शत्रुप्रत्ययः
प्रस्मै पदिनः एव वदति सर्वदा तथैव भवति सामान्यतया तत्र अपवादः कोऽपि अस्ति वि नास्ति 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 किमर्थमया उक्तं तथा नाम निच् प्रत्ययः यदि भवति तद् पुनः काम्प्लेक्स् भवति इति मया न उक्तम् इदं निच् प्रत्ययः भवति तदा आत्मनेपदि धातूनामपि निच् प्रत्ययस्य प्रयोगे शत्रुत्वं भवति तत्सर्वैरपि नावगम्यते इति कारणेन मया तथा न उक्तः अतः मया तेरि सिवुदु इति कन्नडभाषायां शब्दः अस्ति किल सूच्यवागि तिळिसिबिडुवुदु इति कथयामः किल तथा मया कृतः सत्यं महोदय प्रायशः इदानीं तदेव आवश्यकमिति ये अन्याः प्रायशः अवगन्तुं न शक्नुवन्ति तेषां कृते किञ्चित् भ्रमः तेषां कृते बहुत्स भवन्ति अतः मास्तु इति भगिन्याः प्रश्नस्य उत्तरं प्रायः लब्धमिति मन्ये शैलजा भगिन्याः सामान्यतः तथैव सर्वेषामपि परस्मैधातूनां तथा भवति इति चिन्तयामः तावदेव पुनः अपवादः अस्ति चेत् पुनः अपवादनिमित्तं कदाचित् प्रविशामः अस्तु अस्तु महोदय अग्रे अग्रे यस्य कस्यापि वा अन्यस्य यदि सन्देहः कृपया पृच्छतु नो चेत् अग्रिमं प्राणाघातविषये गच्छामः प्राणाघातं कुर्मः नास्ति अस्तु अग्रिमः श्लोकः पुनः पठामि यः कोऽपि वा मम पठनानन्तरम् अनुपठतु अहं पठामि प्राणाघातान्निवृत्तिः परधनहरणे प्राणाघातान्निवृत्तिः परधनहरणे प्राणाघातान्निवृत्तिः परधनहरणे प्राणाघातान्निवृत्तिः परधनहरणे तद् निवृत्तिः अस्ति महोदय निवृत्तिः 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 अहं तु षष्टिवर्षीयः अस्मि अतः अहम् अस्मिन् वर्षे निवृत्तिः भवामि निवृत्तिः निवृत्तिः प्राणाघातान्निवृत्तिः निवृत्तिः परधरहरणे सम्यमस्तु सत्यवाक्यम् प्राणाघातान्निवृत्तिः परधनहरणे सम्यमः सत्यवाक्यम् काले शक्त्या प्रदानं युवतिजनकथा मूकभावः परेषाम् काले शक्त्या प्रदानं युवजनकथा मूकभावः युवतिजनकथा काले शक्त्या प्रदानं युवतिजनकथा मूकभावः परेषाम् परेषाम् तृष्णा स्रोतो विभङ्गो गुरुषु च विनयः तृष्णा स्रोतो विभङ्गो गुरुषु च विनयः सर्वभूतानुकम्पा सर्वभूतानुकम्पा सामान्यः सर्वशास्त्रेषु सामान्यः सर्वशास्त्रेषु अनुपहतविधिः अनुपहतविधिः श्रेयसामेष पन्थाः श्रेयसामेष पन्थाः अत्र यः कोऽपि वा पदविच्छेदं कर्तुं शक्नोति वा अहं कृतवती अन्यः कोऽपि कर्तुम् इच्छति चेत् अहं न करोमि परन्तु यदि अन्यः केनापि न कृतं चेत् अहं करोमि महोदय अवश्यम् अस्तु प्राणाघातात् निवृत्तिः प्राणाघातात् इति पुल्लिङ्गप्रथम न पञ्चमी एकवचनं निवृत्तिः स्त्रीलिङ्गप्रथम एकवचनं परधनहरणे समस्तपदं नपुंसकलिङ्गसप्तमी एकवचनं संयमः पुल्लिङ्गप्रथम एकवचनं सत्यवाक्यं नपुंसकलिङ्गप्रथम एकवचनं काले पुल्लिङ्ग प्रथम एकवचनं न सप्तमी एकवचनं शक्त्या स्त्रीलिङ्ग तृतीय एकवचनं प्रदान
प्रधानम नपुंसकलिंग प्रथम एक वचनम युवती जन कथा मूक भाव पुल्लिंग प्रथम एक वचनम परेशाम पुल्लिंग षष्ठी बहुवचनम तृणस्रोतो विभंग तृष्णास्रोतो विभंग तृष्णास्रोतो विभंग पुल्लिंग प्रथम एक वचनम गुरुषु पुल्लिंग सप्तमी बहुवचनम च अव्ययम् विनयः पुल्लिंग प्रथम एकवचनम् सर्वभूतानुकंपा स्त्रीलिंग प्रथम एकवचनम् सामान्यः पुल्लिंग प्रथम एकवचनम् सर्वशास्त्रेषु नपुंसकलिंग सप्तमी बहुवचनम् अनुपहत विधिः स्त्रीलिंग प्रथम एकवचनम् श्रेयसाम पुल्लिंग षष्ठी बहुवचनम् एषः पुल्लिंग प्रथम एकवचनम् पंथाः पुल्लिंग प्रथम एकवचनम् अस्तु अत्र येन केनापि दोषः दृष्टः वा कुत्रापि तथा आसीद् वा नास्ति सः स्पष्टः विचारः अस्ति परन्तु मया एकत्र दोषः कश्चन ज्ञातः विधिः इति पुल्लिङ्गः अरे निवृत्तिः इत्यस्ति तत्र भवता एवं स्त्रीलिङ्ग इत्युक्ते अङ्गीकृतं विधिः इत्यत्र पुल्लिङ्गः कथं भवति इति प्रश्नः यदि भवति चेत् तत् पुनः चिन्तयामः एवं संस्कृतस्य वैशिष्ट्यं कथं वर्तते यदि शब्दः धातुसम्बद्धितः भूत्वा धातुसम्बद्धः भूत्वा इकारं प्राप्नोति चेत् तद् स्त्रीलिङ्गः उदाहरणार्थं मतिः पुल्लिङ्गः वा स्त्रीलिङ्गः वा इति प्रश्नः भवति तत्र मतिः इति शब्दः स्त्रीलिङ्गः किमर्थं मन् इति धातुः तदेव रुचिः इति शब्दः अस्ति रुचिः इति शब्दः पुल्लिङ्गः वा स्त्रीलिङ्गः वा इत्युक्ते रुचिः इति शब्दः स्त्रीलिङ्गः कथं रुच् इति धातुः वर्तते अतः वयं संस्कृतं तावत् किञ्चिदिव अधः अथवा अन्तः गभीरतया पश्यामश्चेत् एतत् सर्वमपि ज्ञायते एव तद्दूरं न अस्माकं तेषां दिवसानां समीपे एव वयं स्मः शब्ददर्शनेन एव केवलम् एतस्य किं धातुत्वमस्ति एतस्य रूपमेव भवितुमर्हति इति वक्तुं शक्नुमः वयं तादृशी वर्तते अस्माकं स्थितिरद्य स्थितिः इति शब्दः मया प्रयुक्तः स्थितिः इति शब्दः स्था धातोः प्रत्ययः तस्योपरि एकः प्रत्ययः भवति क्तिन् प्रत्ययः इति क त इन् क्तिन् तिन् प्रत्ययः स्त्रीलिङ्गशब्दः निवृत्तिः शक्तिः मतिः धृतिः कृतिः विकृतिः सुकृतिः इति एते सर्वेपि शब्दाः स्त्रीलिङ्गान्ताः विधिः इति शब्दः तथा नास्ति सः पुल्लिङ्गशब्दः अस्ति किमर्थम् एवं सर्वमपि कथं ज्ञायते भोः इति प्रश्नः भवति चेत् अद्य किञ्चिदेव एतस्मिन् विषये प्रयत्नं किमपि कुर्मः प्रत्येकस्यापि शब्दस्य विच्छेदनं कुर्मः प्रथमः शब्दः प्राण संस्कृतभाषायां प्राण इति शब्दः नित्य बहुवचनशब्दः कदापि मम प्राणः गतः इति न वक्तव्यः मम प्राणाः इत्येव वक्तव्यः अतः प्राण तदनन्तरं घात इत्यस्ति प्राण आघात प्राणाघात इत्यस्ति किल प्राणाघात इत्यत्र प्राणानाम् आघातः इति भवति तत्र आघात इति शब्दं वयं जानीमः तत्रापि पुनः किमस्ति धातुरस्ति तथैव निवृत्तिः वृत् इति धातुरस्ति परधनहरणे हरणम् इति शब्दस्य भवत्या उक्तं नपुंसकलिङ्ग इति अत्यन्तं समीचीनं
हरणम् इति शब्दस्य प्रयोगः वयं प्रायः सम्भाषणशिबिरे अथवा क्वचित् अन्यत्र कृतवन्तः इति मन्ये। अहं पठामि, अहं पठनं करोमि, अहं लिखामि, अहं लेखनं करोमि, अहं पचामि, अहं पाकं करोमि, तथा किम् अहं पचनं करोमि, पाकं न, पचनं करोमि इति तस्य द्वितीयविभक्तौ प्रयोगं कुर्मः। परन्तु प्रथमाविभक्तिरूपं किम् इत्युक्ते तदेव, तस्य कृते वयं वदामः ल्युट् प्रत्ययः, ल्युट् ल यु ल्यु ल्युट् अन्तः ल्युडन्तः इति भवति। प्रत्येकस्य अपि धातोः अधीते इति शब्दस्य अध्ययनं करोति, अध्ययनम् इति तत्र शब्दः, गच्छति गमनं, तरति तरणं, चिन्तयति चिन्तनम्, उपविशति उपवेष्टनम्, तिष्ठति स्थानम्। प्रत्येकस्यापि धातोः एवम् एक तिन् प्रत्ययः अपि भविष्यति, तथैव ल्युट् प्रत्ययः अपि भविष्यति। तत्र विशेषो नाम तत्र अस्माभिः ज्ञातव्यम्, ओहो एतस्य किमपि विशिष्टं रूपमस्ति इति इदानीं वयं यदि वयं चिन्तयामश्चेत् तद् इतोपि सुकरं भवितुमर्हति इति चिन्तयामः। अद्य तिन् प्रत्ययविषयेपि ज्ञातवन्तः, तथैव ल्युट् प्रत्ययस्यापि विषयं ज्ञातवन्तः। वयं तु जानीमः सर्वदा तिन् प्रत्ययः सदा सर्वदा स्त्रीलिङ्गे भवति, ल्युट् प्रत्ययः सदा सर्वदा नपुंसकलिङ्गे केवलं भवति। पश्यति दर्शनं, लिखति लेखनं, पठति पठनं, भोजति भोजनं, पिबति पानं सुलभं, वहति वाहनम्। इदानीं प्रश्नः उद्भवति, अरे कथं ज्ञातं भवता एतत्सर्वम्? एतत्सर्वमपि क्रियापदार्थाः किल। अतः यत्र यत्र एतेषां प्रयोगाः दृश्यन्ते, एतेषां शब्दानां प्रयोगः दृश्यते, तदा तदा अस्माभिः चिन्तनीयः, ओहो अत्र धातुरस्ति, धातोः परिवर्तनेन, धातोः परिवर्तनं कर्तुं कश्चन प्रत्ययस्य योगेन एवम् एतस्य रूपपरिवर्तनं तावदेव, अर्थपरिवर्तनं तादृशम् अधिकं नास्ति इति वयं ज्ञातुं शक्नुमः। अग्रिमः संयमः, यम इति धातुः तत्र अस्ति, वाक्यं, वाक्यम् इत्यस्य वाच्, वचति इति तत्र शब्दस्य रूपं दृश्यते, काले इत्यत्र कल् इति कश्चन धातुरस्ति, शक्त्या इत्यत्र शक्तिः शक्लृ धातुः अस्त्येव, प्रदानम् इत्यत्र दानम् इति शब्दः अस्ति, युवति जन कथा, कथा इत्यत्र कथयति इति धातुरस्ति, मूक भावः, भावः इत्यत्र भूधातोः कश्चन रूपमस्ति। अग्रे तृष्णा स्रोतो विभङ्गः, विभङ्गः इत्यत्र भङ्गः इति भज धातुः, भङ्ग भञ्ज धातुः अस्ति, गुरुषुच विनयः, नी नै धातुः अस्ति विनयः, सर्वभूतानुकम्प, भूत इत्यत्र पुनः भावः, अरे मम भावः भूतः, नैव नैव, तथा न मया उक्तं, भूत इत्युक्ते भवति इति भूतम्, तथैव अनुकम्प कम्प धातु, सामान्यः सर्वशास्त्रेषु अनुपहत न उपहत, विधिः श्रेयसाम् एष पन्थाः इति, सर्वत्रापि यति यथा अहमद्य उक्तवान् सर्वेषामपि प्रायः धातूनां किञ्चिदिव ज्ञानं प्राप्तम्। यदि इतोपि अन्तः गच्छामश्चेत् पन्थाः इत्यस्यापि कश्चन धातुरस्ति, मान्यः इत्यत्रापि कश्चन धातुरस्ति, सामान्यः इति तत्र विशेषः, धनम् इत्यत्र कोऽपि प्रत्ययः अस्ति, कस्य कोऽपि धातोः कश्चन प्रत्ययस्य योगेन धनम् इति भवति इति
सर्वेषामपि सामान्यतः धातुमूलं तु वयं द्रष्टुं शक्नुमः तद्विहाय अन्ये केचन शब्दाः किं प्रातिपदिक रूपं संप्राप्य शब्दाः स्वस्थानं प्राप्नुवन्ति इदानीम् अत्र प्रथमश्लोके प्रथमपङ्क्तौ प्रथमभागे एव अत्र विशिष्टः कश्चन सन्धिविचारः उक्तः अस्ति सः कः नाम प्राणाघात इत्यत्र वयं जानीमः सवर्णदीर्घसन्धिः प्राणानाम् अथवा प्राण आघातः प्राणाघातः तत्र सन्देहः नास्ति प्राणाघातात् निवृत्तिः प्राणाघातात् इति यद्भवति तत्र पञ्चमे विभक्तिरस्ति तकारस्य नकारः परे तर्हि तकारः कीदृशः शब्द अक्षर कीदृशम् अक्षरं नाम सः वर्गस्य प्रथमाक्षरम् वर्गस्य प्रथमाक्षरस्य यदि वर्गस्य अन्तिमाक्षरं परः भवति परं भवति चेत् तत् किं भवति सः तद् सः वर्णः तदक्षरं तस्य वर्णस्य तस्य वर्गस्य अन्तिमं रूपं अन्तिमाक्षरस्य रूपं प्राप्नोति इति वक्तुं शक्नुमः तकारस्य नकारः परे तद् तकारः अपि नकार एव अभूत् प्राणाघातात् निवृत्तिः प्राणाघातान् निवृत्तिः इत्यभूत् एवं केवलं तवर्गस्य वा इत्युक्ते नैव सर्वेषामपि एतद् भवितुम् अर्हति क अक्षरस्य ङ अक्षरस्य प्रयोगश्चेत् तत् ङ इत्येव भवति प्रत्यक् आत्मा प्रत्यङ्गात्मा नकारस्य ङकारः दिम् दिमः दिण्डिमः इति भवति दिम् इति सरि तत् किमस्ति अनुस्वारः वा मकारः वा इति मकार इत्यपि चिन्तयितुं शक्यते तत्र दोषः नास्ति किल दिम् तथा डिमः वर्गस्य अन्तिमाक्षरस्य तथा रूपं भवति इति वयं यदि चिन्तयामश्चेत् तत् सुलभतया अवगन्तुं शक्यते अतः प्राणाघातान् निवृत्तिः परधनहरणे अत्र पुनः शब्दत्रयमस्ति परधनहरणे तत्र समासः भवति इति वयं जानीमः तत्र समस्या नास्ति संयमसत्यवाक्यं काले शक्त्या प्रदानं योतिजनकता मूकभावः परेषां तृष्णा स्रोतो विभङ्गः गुरुशिविनय सर्वभूतानुकम्प सर्वभूतानुकम्प इत्यत्र सन्धिः सवर्णदीर्घसन्धिः सर्वभूत अनुकम्पा इति भवति सामान्यः सर्वशास्त्रेषु अनुपतः अनुपहतविधिः सर्वशास्त्रेषु सप्तमी विभक्तिः अस्ति उ षु उकारस्य अकारः परे तद् वकारं प्राप्नोति इति वयं जानीमः सर्वशास्त्रेषु अनुपहतविधिः श्रेयसामेषपन्थाः इति इदानीम् एतस्य अर्थस्य किञ्चिदिव प्रयत्नं कुर्मः प्राणाघातात् निवृत्तिः प्राणस्य आघातात् व्यापादनात् प्राणानाम् आघातात् प्राणस्य हननात् निवृत्तिः तस्मात् दूरे भवनं दूरे तिष्ठ दूरे स्थानं प्रथमं परधनहरणे संयमः अन्येषां धनप्राप्तिविषये अथवा अन्येषां धनस्य हरणं तत् स्वीकरणसन्दर्भे अस्माकं मनसि संयमः भवतु प्रथमं किं कर्तव्यं प्राणाघातदोषात् दूरे तिष्ठामः प्रथमं द्वितीयं नाम प्राण परधनहरणात् हरणस्य विषये अस्माकं महान् संयमः भवतु तृतीयं नाम अस्माकं वाक्यं सत्ययुतं भवेत् सत्यं च भवेत् अस्माकं वाक्यं काले शक्त्या प्रदानम् काले नाम यदा अपेक्षितः
तस्मिन् काले यस्य कस्यापि वा यदा अपेक्षा भवति तस्मिन्नेव काले प्रदानम् प्रदानम् नाम दानम् तर्हि कीदृशं दानं तत् शक्त्या दानम् यावत् शक्यमस्ति तावत् दातव्यं काले सन्दर्भे चेत् तत्र अस्माकं ह्रिया मास्तु यदि दीयते चेदपि ह्रिया देयं भिया देयम् इति वेदवाक्यमेव वर्तते अहम् अधिकं ददत्तस्मीति मनसि विचारः मास्तु भगवता दत्तमस्ति स्वीकरोतु पश्यामः भगवान् एव दद्यात् इति चिन्तयामः यदि न ददाति चेत् चिन्ता मास्तु अस्माकं भाग्येन लिखितमासीत् तावदेव अग्रिमः अत्यन्तं विशिष्टः शब्दः विचारः अयं युवतिजनकथा मूकभावः युवतिजनानां कथानां विषये युवतिजनानां कथासु अस्माकं मूकभावः अस्य अर्थः कः नाम अरे जानाति वा पार्श्वस्थमार्गे या विद्यते किल युवतिः तस्याः किमभूत् इति किं जातं सा केनचित् मास्तु अस्माकं मूकभावः इदानीं सर्वत्र किं चलति सोशल् मीडिया मध्ये तथा वाट्साप् मध्ये वा स्यात् फेस्बुक् मध्ये वा स्यात् इन्स्टाग्राम् मध्ये वा स्यात् सा किं करोति स्वस्याः चित्रं प्रकाशयति एते सर्वेपि सर्वेभ्यः अपि प्रेषयन्तः ओ एतत् सम्यगस्ति यू लुक् वेरि एक्साटिक् यू लुक् वेरि ब्यूटिफुल् यु आर् गार्जियस् इति सर्वमपि लिखित्वा अन्येषां विषये तु सर्वेपि विषयान् वदन्तः सन्ति युवतिजनानां विषये अस्माकं कदापि वा वाक्यं न स्यात् इत्युक्ते तेषां कृते गौरवं प्रथमं द्वितीयं नाम तदस्माकं चित्तेपि न प्रविशेत् सः विचारः कुतः परेषां युवतिजनकथा मूकभावः भवेत् तृष्णा स्रोतो विभङ्गः गुरुषु यदि गुरुः अस्माकं पुरतः अस्ति चेत् तेषां पुरतः तेषु अस्माकं किं भवेत् नाम तृष्णा स्रोतः विभङ्गः अस्माकम् आशायाः स्रोतः अस्माकम् आशायाः आशयः मूलं किमपि अस्ति चेत् तस्य पूर्णतया भङ्गः केवलं गुरुशुश्रूषा एव अस्माकं कर्म विभङ्गः नाम तृष्णा अस्ति चेत् आशा अस्ति चेत् तस्यः दोषतः दोष एव त्यक्तव्यः आशा त्यक्तव्यः आशा त्यक्तव्या कुत्र गुरूणां पुरतः अव्याजकरुणामूर्तिः अज्ञानध्वान्तदीपिका इति ललितासहस्रनाम्नी भवति सा कीदृशी अस्ति नाम ललिता त्रिपुरसुन्दरी अव्याजकरुणामूर्तिः निर्व्याज करुणा अस्ति तस्याः व्याज नाम कन्नडभाषायां नेप अव्याज करुणा नेपविल्लदन्तः करुणे अस्माकं किमस्ति यदि अहं किमपि प्रीतिं दर्शयामि चेत् मम कृते किमपि असहायं भवेत् अग्रे मम कृते किञ्चिदिव अधिकं लप्सेत मम कृते एतद् भवेत् तथा नास्ति गुरूणां पुरतः किं भवेत् तृष्णा स्रोतः स्रोतः नाम मूल सेले इति कन्नडभाषायां पते तृष्णा स्रोतः विभङ्गः तस्य नाशः गुरुषु च विनयः गुरौ तु विनयः अपि भवेत् विनयः भवेत् सर्वभूतानुकम्पा सर्वभूतेषु अनुकम्पा अपि भवेत् अग्रिमः सामान्यः सर्वशास्त्रेषु अनुपहतविधिः एते विचारः अथवा एषः विचारः सर्वेष्वपि शास्त्रेषु न उपहतविधिः उपहत नाम न कुत्रापि एतस्मिन् विषये बाधा आनीता अस्ति नैव नैव एषः समीचीनः नास्ति एतत् त्यजतु इति नास्ति एते सर्वेपि विचाराः तत्र उक्ताः एव प्राणाघातं मा कुर्वन्तु परधरस्य हरणं मा करोतु सत्यवाक्यं सदा वदतु काले अवश्यं ददातु युवतीनां विषये महिलानां विषये चर्चा मास्तु कृष्ण आशायाः भङ्गः सदा भवतु आशा नाम मनुष्याणां काचित् आश्चर्यशृङ्खला इति भवति अतः तद् मास्तु गुरूणां विषये विनयः भवतु
सर्वभूतेषु अनुकंपा दया वा भवतु दयेल्लदा धर्म यावुदय्या सर्वशास्त्रेषु न उपहत विधिः हता नाम निष्कासितः मारितः न उपहत विधिः अयम् निष्कासितः विचारः नास्ति अस्ति न अस्ति तावत् एषः श्रेयसां पन्थाः श्रेयः नाम वयं जानीमः अभ्युदय निःश्रेयः इति शब्दद्वयं वयं जानीमः अभ्युदयो नाम ऐहिक सुखप्राप्तिः निःश्रेयः नाम पारलौकिक सुखप्राप्तिः श्रेयः नाम मोक्षः मुक्तिः अतः श्रेयसाम् इत्युक्ते मोक्षस्य कृते अयमेव राजमार्गः अयमेव प्रमुखः मार्गः अयमेव एक एव मार्गः अतः अयं भवत्तस्माकं पन्था पन्थाः इति कविः वदति मम कृते अन्यत्र क्वचित् गमनमस्ति इदानीम् अतः श्लोकं श्लोकविवरणं स्थगयामि परन्तु अत्र कोऽपि सन्देहः चेत् कृपया पृच्छन्तु शीघ्रम् अग्रिमं श्लोकमपि पठित्वा गन्तुं शक्नुमः यस्य कस्यापि वा सन्देहः वा यत्र कुत्रापि यदि नास्ति अग्रे गच्छामः अग्रिमं श्लोकं पठित्वा विरमामः अग्रिमः श्लोकः अस्ति प्रारभ्यते न खलु विघ्नभयेन नीचैः प्रारभ्यतेन खलु विघ्नभयेन नीचैः प्रारभ्य विघ्नविहता विरमन्ति मध्याः प्रारभ्य विघ्नविहता विरमन्ति मध्याः विघ्नैः पुनः पुनरपि प्रतिहन्यमानाः विघ्नैः पुनः पुनरपि प्रतिमन्यमानाः प्रारब्धमुत्तमगुणा न परित्यजन्ति एवं प्रारब्धम् उत्तमगुणाः जनाः न परित्यजन्ति इति उक्तवन्तः सन्ति किं तत् प्रारब्धम् इति पुनः आगामिकक्षायां चिन्तयामः यदि नास्ति चेत् सन्देहः यस्य कस्यापि वा सन्देहः अस्ति चेत् कृपया पृच्छन्तु अस्तु नास्ति इति मत्वा विरमामः कक्षायाः